ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं सप्तदशं दशकं ध्रुवचरितवर्णनम्। उत्तानपादनृपतेः मनुनन्दनस्य जाया बभूव सुरुचिः नितरामभीष्टा अन्यासु नीतिरिति भर्तृरनादृता सा त्वामेव नित्यमगतिः शरणं गदाभूत् उत्तानपादनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्टा अन्यासु नीतिरिति भर्तृरनादृता सा त्वामेव नित्यमगतिः शरणं गताभूत्। अङ्के पितुः शुरिचिपुत्रकमुत्तमन्तं दृष्ट्वा ध्रुवः किल सुनीति सुतोधिरोक्ष्यन् आचिक्षिपे किल शिशुः सुतरां सुरुच्या दुस्सन्त्यजा खलु भवद्विमुखैरसूया अङ्के पितुः शुचिपुत्रकमुत्तमन्तं दृष्ट्वा ध्रुवः किल सुनीतिसुतोधिरोक्ष्यन् आचिक्षिपे किल शिशुः सुतरां सुरुच्या दुस्सन्त्यजा खलु भवद्विमुखैरसूया त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरुक्तिनिहतस गतो निजाम्भां सापि स्वकर्मगति सन्तरणाय पुंसां त्वत्पादमेव शरणं शिशवे शशंस त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरुक्तिनिहतसगतो निजाम्भां सापि स्वकर्मगतिसन्तरणाय पुंसां त्वत्पादमेव शरणं शिशवे शशंस आकर्ण्य सोऽपि भवदर्चननिश्चितात्मा मानीनिरेत्य नगरात् किल पञ्चवर्षः
किल पञ्चवर्षः सन्दृष्टनारदनिवेदितमन्त्रमार्गः सन्दृष्टनारदनिवेदितमन्त्रमार्गः त्वामारराध तपसा मधुकाननान्ते आकर्ण्यसोऽपि भवदर्शननिश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः सन्दृष्टनारदनिवेदितमन्त्रमार्गः त्वामारराध तपसा मधुकाननान्ते ताते विषन्नहृदये नगरीङ्गतेन श्रीनारदेन परिसान्त्वितचित्तवृत्तौ बालस्त्वदर्पितमनाः क्रमवर्धितेन निन्ये कठोरतपसा किल पञ्चमासान् ताते विषन्नहृदये नगरीङ्गतेन श्रीनारदेन परिसान्त्वितचित्तवृत्तौ बालस्त्वदर्पितमनाः क्रमवर्धितेन निन्ये कठोरतपसा किल पञ्चमासान्. श्लोकास् 1 to 5 दशकं 17.